ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। Now we are practicing 33rd shlokam from chapter 2. Yes. अथ चेत्त्वमिमं धर्म्यम् अथ अथ चेत्त्व चेत्त्वमिमं चेत् धर्म्यम् वेरी गुड अथ चेत्त्वमिमं धर्म्यम् अथ चेत्त्वमिमं धर्म्यम् 3 times चेत्त्वमिमं धर्म्यम् अथ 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 चेत्त्वमिमं धर्म्यम् संग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि 3 times can you tell अथ अथ चेत् चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च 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 हित्वा पापमवाप्स्यसि हित्वा हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि ओके ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः sorry correct tata either ways you can say tata or double sa also you can pronounce so that is not a mistake because when you are pronouncing it comes like that okay yes either way tata ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि two more times you say tata swadharmam kirtim cha hitva papamavapsyasi ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि very good okay now we'll say the entire shloka अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि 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 ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि okay now we'll say the entire shlokam you tell 3 times okay Yes. अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि
ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि. Now I'll say one time, you also tell one time. Okay. अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि. अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि. Very good. Okay. ॐ सर्पश्लोक अक्षरदोषनिवारणम् एतत्फलं श्रीकृष्णपादारविन्दार्पणमस्तु. हरिः ॐ. हरि ओं तत्सत्.